गायत्रीमन्त्रेण पात्रान् सम्प्रोक्षेद सत्यं वरदेन प्रघिञ्जामि नैवेद्यं निवेदयामि ॐ प्राणाय समाः ॐ अपानाय समाः ॐ व्यानाय समाः ॐ उदानाय समाः ॐ समानाय समाः ॐ ब्रह्मणे नमः मध्ये पानीयं समर्पयामि पुनर्नैवेद्यं निवेदयामि ॐ प्राणाय समाः ॐ अपानाय समाः ॐ व्यानाय समाः ॐ उदानाय समाः ॐ समानाय समाः ॐ ब्रह्मणे नमः नैवेद्यं समर्पयामि हस्तप्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि सद्गुरु साईनाथ देवताभ्यो नमः प्रार्थनापूर्वक नमस्कारं करोमि।